हाँ, हरि ओम। श्रूयते किल? श्रूयते। महतः प्रमोदस्य अयमवसरः सर्वेभ्यः नमो नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुष्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। उत्तरवङ्गप्रान्तस्य संस्कृतभारती कार्यकर्तृभ्यः संस्कृतानुरागिभ्यः संस्कृतसेवकेभ्यः स्वागतम्। अधुना अत्र करोना इति या देवता विलयताण्डवं करोति, शनैः शनैः सा शाम्यति इव भाति। तेन कारणेन वयं सर्वेपि सम्मिलिता भवामः। आभारतं यत्र कुत्रापि यः कोऽपि भवतु नाम प्रसिद्धाः महापुरुषाः, विद्वांसः, विख्याताः सर्वत्रापि स्वकीयं वाग्व्यापारं प्रसारयितुं वयम् अवकाशं लब्धवन्तः। अस्मिन्नेव कार्यक्रमे संस्कृतभारती एतादृशान् अनेकान् कार्यक्रमान् निर्वहति। इतः पूर्वमपि सर्वेषां प्रायः भारते विद्यमानानां विदुषां व्याख्यानानि अस्माभिः श्रुतानि। तेषु व्याख्यानेषु अस्य जनस्यापि ममापि अवकाशः लब्धः, भवतां सान्निध्यं प्राप्तं, भवतां सौजन्यं प्राप्तम्। अयमेकः अवसरः। अद्य आश्विनपूर्णिमा भवति। पूर्णिमायां वाल्मीकिः जन्मलेभे इति ऐतिहासिकाः कथयन्ति। तत्र कारणमपि भवति। प्रायः ये पूर्णिमायां जनिं लब्धवन्तः ते लोकोत्तराः सञ्जाताः। तेषां दृष्टिकोण एव विलक्षणः भवति, भिन्नः भवति। ते च युगपुरुषाः भवन्ति इत्यत्र नास्ति संशयः। यथा व्यासभगवान् पूर्णिमायामेव जन्म लब्धवान्, बुद्धः पूर्णिमायामेव जन्म लब्धवान्, गुरुनानकः सोऽपि पूर्णिमायामेव जन्म लब्धवान्। यतः अस्य जीवस्य अंशः अस्य पूर्णिमा दिनस्य कश्चन विशेषः भवति। षोडशकला प्रपूर्णस्य भगवतः अंशरूपेण जीवस्यापि केचन अंशाः अत्र विशिष्टाः भवन्ति। षोडशकलासु सर्वेषां प्रायः पञ्चकलाः भवन्ति सामान्यजनानाम्। अष्टकलाभ्यः अधिकाः कलाः भवन्ति विशिष्टपुरुषाणाम्, अवतारपुरुषाणां, युगपुरुषाणां च।
एवं क्रमेण वयं पश्येम भगवान् व्यासः 18 पुराणानि लिखितवान्, महाभारतं लिखितवान्, वेदानपि विभक्तवान्, ब्रह्मसूत्राणि रचयामास। तादृशः विशिष्टः सः साक्षात् अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनशम्भुः भगवान् बादरायणः। अतः बादरायणः तादृशः त्रिमूर्तिस्वरूपः इति प्रसिद्धिं लेभे। एवमेव बुद्धः अपि स्वजीवनं सर्वमपि सत्यशोधनाय समर्प्य बोधिसत्वप्राप्तिं बुद्धप्राप्तिं प्राप्य अनुगम्य बौद्धमतस्य बौद्धधर्मस्य बौद्धदर्शनस्य सर्वेषां कृते उद्बोधनं कृतवान्। तादृशः महान् महात्मा बुद्धः भवति। एवमेव इतरधर्माणामपि सर्वेषामपि पूर्णिमायाः वैशिष्ट्यं वर्तते इत्यत्र नास्ति संशीतिः। अधुना वाल्मीकिः अस्मिन्नेव दिने जन्म लेभे। अत एव वाल्मीकिजयन्त्युत्सवः संस्कृतभारती माध्यमेन समामन्यते। विशेषतया उत्तरवङ्गप्रान्ते च अयं कार्यक्रमः सुस्थापितः। अस्मिन् कार्यक्रमे अहं भागं लब्धवान् इति अवकाशं दत्तवन्तः भवन्तः इति विशेषतया संस्कृतभारती समायोजकेभ्यः मदीयान् धन्यवादान् वितनोमि। विषयः कः स्वीकर्तव्यः इति सन्दिहानः अहमासम्। तस्मिन्नेव समये अस्माकमेव कल्याणशिष्यः भवति अस्माकं समीरः। स उत्तरभारतात् आगतः दक्षिणभारतं प्रति। दक्षिणमलयमारुताः उत्तरभारतं प्रति गच्छन्ति, उत्तरहिमहैमनमारुताः दक्षिणभारतं प्रति आगच्छन्ति। किन्तु अयम् उत्तरदिशः मलयमारुतं नाम मलयसुगन्धि आनीतवान्। अयं कस्मिन् विषये वक्तव्यः चेत् विषयः निर्धारितो भवति। अयं विषयः समीचीनः भवति इति तेन शीर्षकं भवद्भिः कदाचित् अनुमोदितं दत्तमस्ति। नाम वाल्मीकेः सामाजिक समरसता अस्मिन् विषये वक्तव्यमिति। अधुना वाल्मीकिः इति नाम एव स्वस्य इतिहासं दर्शयति। नाम वल्मीकात् भवति इति वाल्मीकिः, अत एवं प्रीत्याः दशरथस्य पुत्रः दाशरथी इति तथा भवः उद्भवः एवं रूपेण तत् कथ्यते। स तु व्याकरणांशः भवति। नाम वस्तुतः तस्य नाम किम्? ऐतिहासिकाः अपि बहु अन्वेषणं कृतवन्तः। तदन्वेषणे रत्नाकरः इति तस्य पूर्वं नाम इति कथ्यते। अयं रत्नाकरः कदाचित् अरण्येषु वसति स्म। अरण्येषु वसन् स्वकुटुम्बपरिपोषणार्थं किमपि धनम् आहरणीयमिति कृत्वा महान् चोरः सञ्जातः। चौर्यं करोति स्म। अरण्ये इतस्ततः आगतान् गतांश्च
पान्थान् अनुरुध्य अवरुध्य पीडयित्वा तद्धनं स्वीकरोति स्म। एवं रूपेण ततः गमने सर्वेपि क्लेशम् अनुभवन्ति, अनन्तरं भयभीताः भवन्ति। दैनन्दिनकार्यक्रमः अयमेव भवति। स च तेन धनेन स्वकुटुम्बस्य समृद्धं सौकर्यादिकं करोति स्म। एवं गच्छति कालः, तस्य किमपि सामान्यतया ज्ञानमपि नास्ति, केवलम् आर्जनं, भोजनं, सुखसन्तोषानुभवः, एतत् त्रितयमेव जीवनलक्ष्यमासीत्। कदाचित् भगवतः अनुग्रहेण काश्चन घटनाः भवन्ति। एकस्मिन् समये मुनयः ततः गच्छन्ति स्म। मुनीनामपि पीडनमयं कृतवान्। मुनयः अत्यन्त सहनशीला भवन्ति। तदानीं तस्य पीडाम् अनुभवन्तः एव पृष्टवन्तः, अधुना धनमार्जयति, धनार्जनं धर्मेण भवेत्, अधर्मेण त्वं धनमार्जयसि किल, तर्हि अधर्मेण पापं भवति। धनस्य भोक्तारः भवदीय परिवारजनाः भवन्ति, तर्हि पापभोक्तारः के भवन्ति इति पृष्टवन्तः। अयं प्रश्नः मार्मिकः। तेन कारणेन सद्यः स गृहीतवान्। तर्हि सद्यः गृहीत्वा कः पापं स्वीकरोति? तर्हि एकवारम् अहं स्वपरिवारजनान् पृच्छामि इति कृत्वा गृहमागत्य स्वपरिवारजनेषु अत्यन्तमुख्यतमा भवति पत्नी। अहं प्रतिदिनं कथमपि भवतां पोषणं करोमि, धनमार्जयामि, किन्तु अन्याय्येन चौर्येण कर्मणा अहम् आर्जयामि। चौर्यस्य फलं त्वया भुज्यते वा इति चेत् अहं कथं भुञ्जे? भवान् मम पोषणस्य उत्तरदायी भवति। तर्हि उत्तरदायी भवति चेत् स्वकीयं कार्यं करोति, तर्हि तस्य पापं नाहं भुञ्जे। एवमेव पुत्रस्य, ज्येष्ठस्य, मध्यमस्य, कनिष्ठस्य ये परिवारे बान्धवा आसन् सर्वानपि पृष्टवान्, कोऽपि तत् पापं स्वीकर्तुं नाङ्गीकृतवान्। तेन कारणेन विरक्तः अयं कदाचित् अरण्यं गत्वा वैराग्यभावनया आसीत्। तस्मिन्नेव समये एतावत् पर्यन्तं यत् कथानकमस्ति तत् लोकप्रचारे एव वर्तते। तत्तु अस्माभिः सर्वत्र प्रायः नाटकादिषु इतररूपकेष्वपि दर्श्यते। आभारतम् इदं कथानकं वर्तते इति मन्ये। तर्हि एतावत्पर्यन्तं पूर्ववृत्तान्तः। अनन्तरं स च तपः कुर्वन् यदा स्थितः आसीत्, तेन तपसा स्वकीयं शरीरमपि शुष्कं जातं, शरीरस्पृहापि नासीत्। अतः एते ये पिपीलिकाः सन्ति, पिपीलिकाः अपि तदुपरि वल्मीकं कृतवन्तः। तदपि न ज्ञायते। तत्तपसा सन्तुष्टः भगवान् प्रत्यक्षीभूतः। तस्य कृते समग्रमपि तत् ज्ञानं प्रदत्तवान्। तेन च अयम् अत्यन्तं
विवेकवान् जातः, ज्ञानवान् जातः, ततः रामायणं लिखितवान्। रामायणम् एकं तस्य काव्यं, पुनः योगवासिष्ठमपि तस्यैव काव्यमिति कथयन्ति। एकत्र प्रवृत्तिमार्गः, अपरत्र निवृत्तिमार्गः इति। अधुना वयं पश्येम, तर्हि प्रवृत्तिमार्गे विद्यमानं रामायणं परिशीलयामः। अधुना रामायणस्य प्रथमश्लोकः अस्माभिः ज्ञायते एव। अस्तु नाम, सः कुत्रत्यः, कदा आसीत् इत्यस्मिन् विषये एतावता न निर्णीतम्। अत एव सः आदिकविः इति कथ्यते। आदिकवि चतुरास्यौ कमलवल्मीकभुवौ वन्दे। कश्चन श्लोकः वर्तते, नाम कमलभवः कः भवति? कमलभूः ब्रह्मा। वल्मीकभूः कः भवति? वाल्मीकिः। तर्हि कमलभूः ब्रह्मा किं कृतवान्? वाल्मीकिः किं कृतवान्? सोऽपि आदिकविः, स्वयंभूः, सर्वेषां लोकानां स्रष्टा कर्ता भवति। नाम तदेव किल, नियतकृतिनियमरहितां लादैकमयीम् अनन्यपरतन्त्रां निर्मितमादति भारती कविर्जयति इत्यस्मिन् विषये तेन सह ब्रह्मणापि सृष्टिरपि सूचिता भवति। ब्रह्मणः सृष्टेरपि कविसृष्टिः गरीयसी भवति इति तत्र जयति इत्यनेन मम्मटेन प्रतिपादितम्। एवं रूपेण सः चतुराननः भवति। चतुराननः कः भवति? अस्माकं ब्रह्मा चत्वारि आननानि यस्य स चतुराननः, स एव चतुरास्यः। पुनः चतुरास्यः अयमपि भवति। चतुरः निपुणम् आस्यम्, आस्यं नाम वचो विन्यासः। चतुरः भवति, सोऽपि चतुरानन एव भवति। उभावपि आदिकवि। नाम ब्रह्मणः मुखात् वेदाः निर्गताः, अस्य मुखात् रामायणं निर्गतम्। वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। इदं वाक्यमस्माभिः श्रूयते। प्राचेतसो नाम कः भवति? अयमेव वाल्मीकिः। अत एव अयं वेदस्वरूपः इति सर्वेपि वयम् अङ्गीकुर्मः। यतः रामायणं वेदसमानं भवति। नाम तत्र किमासीत्? ब्रह्मा वाल्मीकिः उभौ किल। ब्रह्मा किं कृतवान्? लोकं निर्मितवान्। अयं वाल्मीकिः किं निर्मितवान्? श्लोकं निर्मितवान्। तस्य मुखात् मानुषादप्रतिष्ठान्त्वमगमशाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधिः काममोहितम्। अयं श्लोकः निर्गतः। अहो नूतनश्छन्दसाम् अवतारः इति तदानीं श्लोकः तेन निर्मितः। लोके विद्यमानं श्लोकं स्वीकृत्य शकारलकारयोः एकीकरणं कृत्वा, नाम शकारः लकारश्च द्वौ मेलयित्वा श्लोकं निर्मितवान्। ततः पूर्वं छन्दः इति कथ्यते स्म। अहो नूतनश्छन्दसाम् अवतारः इति कथ्यते। तादृशः अयं वाल्मीकिः, चतुराननः, अत्यन्तनिपुण वाक्। तादृशः अयं वाल्मीकिः। वाल्मीकिविषये तत्तु यद्यपि सः कदाचित् जानपदे आसीत् इति ज्ञायते। सर्वेपि वयं जानपदा एव, यतः मुनयः ऋषयः सर्वेपि जानपदेष्वेव वर्तन्ते स्म। इत्युक्ते अरण्येषु वसन्ति।
तादृशाः अनेके सन्ति। तद् सम्भवा एव वयं भवामः, तद्गोत्रजा भवेम, वयं च तेभ्यः भिन्नाः न भवेम। नागरिकाः अनन्तरं संवृत्ताः, तत् अध्ययनेन आजीविकया एतत् सर्वमपि अनन्तरमागतम्। तर्हि एतादृश वाल्मीकिः अरण्येषु वसन्नेव रामायणं लिखितवान्। प्रथमतः रामायणमेव पश्येम। रामायणे 7 काण्डाः सन्ति इति वयं जानीमः। उत्तरकाण्डोऽपि वाल्मीकिनेव रचितं, यतः स्वयं पात्ररूपेण प्रस्तुतः भवति। तत्रापि वयं पश्येम। तर्हि एकः श्लोकः प्रसिद्धो भवति। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अत्र नाम रामाय नमः। रामः एकं नाम, रामभद्रा इति अपरं नाम, रामचन्द्र इति तृतीयं नाम, वेधसे इति चतुर्थं, रघुनाथ इति पञ्चमं, नाथ इति षष्ठं, सीतायाः पतये नमः, सीतायाः पतये सप्तमं। 7 नामानि अत्र सन्ति। तर्हि 7 एव किमर्थम् इति चेत् रामायणे 7 काण्डानां विषयः एकैकमपि नाम एकैकस्य काण्डस्य प्रतीकरूपेण निर्दिष्टो भवति। पश्यन्तु, तत्र रामः इति पदं वसिष्ठेन पुत्रकामेश्चानन्तरं ज्येष्ठपुत्रत्वेन यः जातः तस्यैव कृतं स एव रामः। अत एव रामाय इत्यनेन बालकाण्डः। रामभद्रा इत्यनेन सर्वेषां जनानाम्, अधुना किं भवति, सामाजिकसमरसता किल, सर्वानपि समता ममता इति गच्छते किल, समता ममता आभ्यां गुणाभ्यां पश्यति स्म। अत एव सर्वेषां भद्रं भवतु, सर्वेषां कल्याणं भवतु। तर्हि सर्वेषां कल्याणप्रदः रामः इति सर्वेपि अयोध्यावासिनः रामं रामभद्रा इति आह्वयन्ति स्म। एवमेव कदाचित् भवभूतिः कथयति सुमन्त्रमाध्यमेन, ननु रामभद्र एव प्रत्युपचारस्वभते। यदा अनन्तरं राज्यपट्टाभिषेकः जातः तस्मिन् समये सुमन्त्रः मन्त्री भवति, अयञ्च महाराजः भवति। ननु महाराजा इति अर्धोक्ते इति कथयति चेत् रामभद्र एव प्रत्युपचारस्वभते। कुत्र? अयोध्याकाण्डे सर्वेपि रामभद्र इति कथयन्ति स्म। सर्वेषां जनानां किं भवति, अयमेव कल्याणं करोति इत्यत्र इतः समरसतायाः उदाहरणम् अन्यत् किमस्ति भो? अयोध्याकाण्ड सर्वोऽपि रामे कल्याणभावनां, राम एव जनेषु कल्याणभावनां धत्ते इति अवगम्यते। अत एव रामभद्राय। तदनन्तरम् अयमेव रामः आहूतस्याभिषेकाय विसृष्टस्य वनाय च न मया लक्षितः कस्यात् स्वल्पोऽप्याकारविभ्रमः इति कथयन्ति। इत्युक्ते श्वः पट्टाभिषेकः, मुहूर्तः निश्चितः। यौवराज्यपट्टाभिषेके रामः निश्चितः, चितः। अत्रान्तरे किमागतं नाम कैकेयी कथयति गच्छ वनम् इति चेत् सद्यः वनं गतवान्। यदि अन्यादृशो भवति चेत्, अन्यः भवति चेत्, अधुना सद्यः एव तस्य कदाचित् हृदयस्पन्दनं भवति, हृदयस्थगनं जायते। तादृशेऽपि समये अस्य मुखे कदाचिदपि परिवर्तनं नास्ति।
विशिष्टस्य न मया लक्षितस्तस्य स्वल्पोऽप्याकारविभ्रमः आकारे कदाचिदपि क्रोधो वा न कदाचित् असन्तोषो वा न द्रष्टुं शक्यते इति अयं विषयः अत्र प्रतिपादितो भवति। अयं च गतवान् कुत्र? दण्डकारण्यम् अरण्यवासार्थं गतवान्। अरण्यवासेऽपि सः जानपदैः सह उषितवान् भो, अपि च सामाजिकैः सह उषितवान्। एकत्र नागरिकैः सह अयोध्यानगरे सर्वेषां प्रीतिपात्रमासीत्, अन्यत्र तत्रापि प्रीतिपात्रमासीत्। नाम पश्यन्तु, कदाचित् ये केचन भवन्ति सामाजिकाः, तेषु नागरिकाणाम् उपरि कश्चन प्रीतिभावः भवति, स्नेहः भवति, जानपदानाम् उपरि तथा न भवति इति चिन्तयन्ति, किन्तु तत्र रामस्य विषये तदेव अस्ति। अयं रामः कः? वाल्मीकिरेव। नाम वाल्मीकिरेव नायकरूपं धृत्वा स्वकीयभावनां प्रकाशयति नायकमाध्यमेन। अयमेव नायकः तत्र गत्वापि नाम अरण्यकाण्डे बहु सम्यक् प्रदर्शयति। अत एव रामचन्द्र इत्यनेन, यतः इतः पूर्वं कीकारण्यमासीत्, पिपीलिकाः अपि न गच्छन्ति स्म तस्मिन् दण्डकारण्ये, तत्र विद्यमानान् कण्टकान् सर्वान् अपि शोधितवान्। विशेषतः रावण अनुचारिणः अनेके सन्ति, 14,000 राक्षसाः सन्ति, खरः अस्ति, दूषणः अस्ति, त्रिशराश्च अस्ति, एतेषां सर्वेषामपि हननं कृतवान्। अत एव स च कीकारण्ये विद्यमानमपि चन्द्रज्योत्स्नया सम्यक् प्रकाशितवान् वनं, सर्वमपि जनं प्रकाशितवान्। अत एव रामचन्द्र इत्यनेन अरण्यकाण्डवृत्तान्तः आयाति। अनन्तरं च वेधसे इति शब्दः अस्ति किल, तत् किष्किन्धाकाण्डवृत्तान्तं सूचयति। यदा हनुमान् तत्र किष्किन्धानगरात् उपान्त्ये ऋषिमुखपर्वतं प्रति रामलक्ष्मणौ आगतौ, तदानीं गत्वा रामं यदा दृष्टवान्, अयं च सामान्यो नास्ति, 14 भुवनानि सर्वाण्यपि कदाचित् नाशयित्वा स्वयं सृष्टुं प्रभवति। अत एव ब्रह्मस्वरूपः इति एकः विषयः, साक्षात् सृष्टिं कर्तुं शक्नोति इति अयं ब्रह्म। अत एव वेधसे इत्यनेन सुग्रीव राम सम्मेलनं, हनुमत् राम सम्मेलनं, एतद्वयमपि तत्र जातं, यत्र च साक्षात् ब्रह्मस्वरूपत्वं रामस्य ज्ञातुं शक्यते। अत एव किष्किन्धाकाण्डवृत्तान्तः। अनन्तरम् अयं तत्र रघुनाथ इति कथ्यते किल, तत्र हनुमान् लङ्कां प्रति गतवान्। लङ्काकाण्डे सुन्दरकाण्ड इति नामापि भवति। ते सुन्दरकाण्ड इत्येव वाल्मीकेः नाम, लङ्काकाण्डमिति इतरे कथितवन्तः। तद् सुन्दरकाण्डे लङ्कानगरे घोषितवान्, जयेत्यति बलो रामो लक्ष्मणश्च, एवं रूपेण कथितवान् महाबलः हनुमान्। नाम तत् कथयित्वा जयेत्यति बलो रामो लक्ष्मणश्च महाबलः, तत् कथयित्वा रघुनाथ इति नाम खण्डखण्डान्तरेषु अत्यन्तं प्रसिद्धं कृतवान् इति कथनेन रघुनाथ इति शब्दः तत् सुन्दरकाण्डं सूचयति। नाथ इति पदेन रावयति इति रावणः सर्वानपि रोदयति, तादृशं रावणं निहत्य सर्वेषां कृते नाथः जातः इति नाथाय। अनन्तरं सीतायाः पतये नमः, सीतापतये नमः इति वक्तव्यं। सीतायाः पतये नमः इत्यनेन सीतायाः इति एकं पदं, पतये इति अन्यत् पदं कृत्वा
यद्यपि सीता वियोगः जातः पुनः तत्र अरण्यवासः कारितः रामेणैव सीता परित्यागः कृतः किन्तु उभावपि अन्योन्यं तस्य चास्यां प्रतिशतम् अस्याः मनः तत्र तस्य च तस्य मनः अत्र वर्तते इति अद्वैतं सुखदुःखयोरनुगतम् एवं रूपेण उभयत्रापि तद्वर्तते इति कथनार्थमेव सीतायाः पतये नमः इति कञ्चन व्याकरणम् अंशं स्वीकृत्य यद्यपि उभौ एकौ तथापि भिन्नौ इव दृश्येते इति उत्तरकाण्डवृत्तान्तः तेन सूच्यते। अत एव रामायणं ये पठन्ति तेषां कृते संक्षेपेण कालातिपातः न भवेदिति कृत्वा अयं श्लोकः यदि पठ्यते रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः इति अयं श्लोकः अत्यन्तं रामायणसारसङ्ग्रहरूपेण भवति इति अवगम्यते। अधुना वयम् आगच्छेम। एतावत्पर्यन्तं रामायणवृत्तान्तं ज्ञातवन्तः, रामायणे कथमस्ति इति सर्वे भवन्तः जानन्ति एव। प्रस्तुतांशं प्रति आगच्छेम यदि, तदानीं क्रमशः वयं पश्येम समरसता कथमस्ति, सामाजिकसमरसता वाल्मीकेः कथमासीत्, कथं तत्र प्रस्फुटं भवति इति किञ्चित् विस्तरेण रामायणे पश्येम, किञ्चित् सङ्ग्रहेण योगवासिष्ठे पश्येम। नाम योगवासिष्ठमपि वाल्मीकिप्रणीतमिति कथ्यते, अस्तु नाम तथापि तद् कियत्पर्यन्तम् इति एतावता निश्चयो न जातः, किन्तु तत्र तथैव वर्तते। यतः अयं व्यासः प्रायः तत् समग्रमपि वेदान्तदर्शनं तेन विस्तारितं चेत् ततः पूर्वतनः अयम् अस्माकं वाल्मीकिरपि तथा कृतवान् इति किञ्चित् आध्यात्मचिन्तनं तेन कृतमिति योगवासिष्ठस्य विषये केचन कथयन्ति। तत्रापि वयं पश्येम। अधुना सामाजिकः इति कथ्यते किल, नाम सामाजिकः इत्यत्र समाजशब्दः वर्तते। समाजो नाम कः भवति? सधर्मिणां समूहः। ज्ञायते किल, समाजः नाम सधर्मिणां समूहः। सधर्मः कः भवति इत्युक्ते ये सहजीवनं, सः आचारः, सः व्यवहारः, सः सुखदुःखाद्यनुभवः, एवं रूपेण येषामस्ति यत्र अस्ति स एव समाजः इति कथ्यते। नाम तेन कथितं पशूनां समजोऽन्येषां समाजोदसधर्मिणां कोशः कथयति। पशूनां नाम एतत् सर्वमपि सधर्माणाः न भवन्ति, एते पशवः। कदा कदाचित् ते च अयं सहजन्मा सः इति तेन सः अपि कलहादिकं करोति। एकस्मादेव नाम एकस्या एव मातुः गर्भात् निष्पन्नौ द्वौ पशु भिन्नभिन्नौ अपि किं कुरुतः, तत् कलहं कुरुतः। अत्रैव रामायणे पश्येम। तर्हि रामायणे तदस्ति। नाम तत्रैव वर्तते वालिसुग्रीवौ, इतरौ च सन्दोपसन्दौ एतादृशरूपेण राक्षसानां विषये वयं जानीमः। नाम विभीषणः, रावणः, पश्यन्तु ते पशवः भवन्ति। सधर्मणां किं भवति? समाजः भवति। अत एव पशूनां समजोऽन्येषां समाजोदसधर्मिणां। तर्हि सधर्माणाः तेषां कृते समाजशब्दः प्रयुज्यते। अधुना समाजे भवाः सर्वेपि वयं सामाजिकाः। सामान्यतया सामाजिकाः वयं भवेम इत्युक्ते सर्वेषाम् आभारतम् आविश्वं
जनानां सर्वेषामपि आहारनिद्रा भयमैथुनानि सामान्यमेतत् समानतया भवन्ति। धर्मो हि एकः विशेषः, अत एव सधर्मा इति कथितवान्। पशूनामपि भवति तत्, किन्तु धर्मस्तु एक एव, सत्यमेव जयते। न अहिंसा परमो धर्मः। सर्वेषु धर्मेषु मतेषु अथवा किं भवति पथिषु पन्था भवति किल, तत्रापि समानतया तेषां तत्र मान्यता भवन्ति। तदेव एटर्नल् ट्रूत् इति कथ्यते। नित्यसत्येषु कदापि इतस्ततः न भवति। येषाम् एतादृशाः धर्माः भवन्ति तेषां तत्र सामाजिक इति नाम व्यवह्रियते। अधुना सामाजिकसमरसता इति कथ्यते किल। नाम अधुना ये दत्तं तैः साहित्यविद्भिः दत्तं स्यात्, यतः समाजरसः इति पदद्वयं सामाजिकरसानुभूतिः सामाजिकेष्वेव भवति इति तत् भवति। नाम तदपि स्वीकार्यं किल, यतः विशेषतः साहित्ये वयम् अत्यन्तं किं भवति मग्नाः, नाम समर्पितप्राणा वयं भवेम यदि सामाजिकसमरसता। नाम रससिद्धाः कवीश्वराः ते एव रससिद्धाः भवन्ति, यतः परदुःखदुःखित्वं भो हृदयसंवादः यत्र भवति स एव समाजः। हृदयसंवादो नाम कदाचित् अहं चिन्तयामि, किं भवति, रामस्य अनेकयात्रा जीवनयात्रा आसीत्। अस्माभिरपि जीवनयात्रा रामस्य यत्र यत्र पदार्पणं कृतं तत्र तत्र गतम्। इत्युक्ते चित्रकूटम् एकस्मिन् वर्षे, अनन्तरं पञ्चवट्याम् एकस्मिन् वर्षे, तद् रामेश्वरे एकस्मिन् वर्षे, श्रीलङ्कापर्यन्तं तेषां यदस्ति तत् कृतं, यतः आभारतं रामः अटितवान्। राम तत्रापि किं भवति, अत एव रामः कः इत्युक्ते रामः मदीयः, अहमेव रामः, मम तोपि कथयति अहमेव रामः, अयमेव रामः, अयं रामो न, तत्रापि रामपदमेव स्वीकृत्य। तदस्तु एकन्तु तत्तु साहित्यिकसम्बद्धं भवति, तत्रापि इयमेव गतिः। अत्र समरसता इत्यत्र रसो नाम रसेनैव सर्वं भवति किल, न हि रसादृते कश्चिदर्थः प्रवर्तते। नाम रसो नाम कः इति चेत् तत्र ऐश्वर्यं माधुर्यमिति गुणद्वयं भवति भो। लोकस्य समरसता सम्पादनाय ऐश्वर्यं माधुर्यम्। ऐश्वर्यं नाम किं भवति, यदि प्रभुः शास्ति चेत् सर्वत्रापि तत्र लॉ एंड ऑर्डर इति कथ्यते। किं भवति, न्यायः दण्डः, न्यायदण्डाभ्यामेव सर्वमपि चलति। तर्हि तत्र किं भवति, प्रशासनं चलति, तदेव ऐश्वर्यं। प्रशासनं सर्वमपि कर्तुं न शक्नोति भो। पश्यन्तु, प्रशासनम् अधुना किं क्रियते, मातुः क्षीरपानं बालेभ्यः शिशुभ्यः अत्यन्तं लाभकारी भवति, आरोग्यदायी भवति इति बहु प्रशासनानि कृतानि। कति मातरः स्वपुत्रं पाययन्ति। एकवारं सर्वेक्षणं कुर्मः चेत् नाम तत्रापि केचन अपवादाः भवन्ति। तत्तु स्वकीयसौन्दर्यस्य हानये स्वस्मात् जातं, स्वस्याः जातमेव पुत्रं न पाययन्ति तादृशाः। यदि कदाचित् नाम अन्यथा न चिन्तयन्तु, मम वचनस्य अभिप्रायः तत्तु मातृप्रेम, भ्रातृप्रेम, पितृभक्तिः एतत् शासनेन कर्तुं न शक्यते। नाम यद्यपि शासनं भवतु, नाम बहु दण्डाः अपि तत्र निर्दिष्टाः भवेयुः, किन्तु तत् कदापि नैव भवितुमर्हति। नाम किं भवति, तत्र ऐश्वर्यं यदस्ति तत्तु समग्रतया ईश्वरत्वम्, अनुशासनं, पालनं, किमपि तत्तु प्रशासनं तत् सर्वमपि न करोति। माधुर्यं यदस्ति
मधुरसम्बन्धः स्थापनीयः। माधुर्यं यदस्ति सर्वेषां कृते, काकः अस्ति किल, काक्याः पुत्रः भवति चेत् स्वशिशुं पालयति, पोषयति। काकः अत्यन्तं कठोरः, करटः इति गच्छते, कस्य कृते काकः कस्मै रोचते? काकः पिकः। तर्हि काकस्य स्वशिशुपालने नाम किं जातं? यत् प्रेमातिशयः वर्तते तदेव माधुर्यम्। इयं मधुरा स्थितिः समाजे भवेत्, सर्वत्रापि मधुरता भवेत्। नाम अधुना वयं पश्येम, व्यक्तिः, परिवारः, समाजः। व्यक्तिविषये आत्मनः कामाय सर्वं प्रियं भवति, उपनिषदपि कथयति। व्यक्तिविषये स्वार्थचिन्तनं सर्वेषां भवति, किन्तु परिवारस्य विषये कदाचित् यजमानस्य भवति, यजमानस्य न पिता यः तत्र स्वामी भवति, मुखिया इति कथ्यते, तादृशस्यैव भवति। यथा वाल्मीकेः रत्नाकरसन्दर्भे सर्वेषां पालनं कर्तव्यमिति कृत्वा केनापि प्रकारेण धनार्जनं कृतवान्। अयं परिवारः, किन्तु सः परिवारः आदर्शपरिवारः न भवति। अस्तु, नाम अनन्तरं समाजः आयाति। व्यक्तीनां समूहः किञ्चित् लघु परिवारः इति कथ्यते, समूहः। अनन्तरं परिवाराणां समूहः समाजः इति कथ्यते। तत्र सामाजिकसम्बन्धाः भवेयुः। सामाजिकसम्बन्धाः के भवन्ति? गुरुशिष्यसम्बन्धः, तत्र मधुरता अनेया भवति। अनन्तरं प्रजापालकसम्बन्धः। तृतीयः अस्ति प्रजापालकसम्बन्धः, स्वामी-भृत्यसम्बन्धः। एवं रूपेण एवमेव मैत्रीसम्बन्धः। त्रयः सम्बन्धाः भवन्ति। प्रजापालनसम्बन्धे भृत्यपालकसम्बन्धः एक एव, मैत्रीसम्बन्धः, अनन्तरं प्रजापालकसम्बन्धः, तदनन्तरं गुरुशिष्यसम्बन्धः। एतेषु समरसता भवति चेदेव समाजः परिवर्धते। पश्यन्तु, किमर्थमिदं कथयामि? नाम अधुना अस्माकमुपरि कदाचित् केचन अन्यथा चिन्तयन्ति। अध्यापको नाम अध्यापक एव भवति भो, तत्र कस्यापि प्रतिषेधो न भवति। अयं कुत्रत्यः, किं वर्गीयः, कस्मात् देशात् आगतः, किं नाम, एतत् सर्वमपि न चिन्त्यते। अध्यापकत्वं नाम तदेव भवति। नाम पश्यन्तु, जाबालः भवति किल, सः कस्य पुत्रः इति, किं गोत्रोऽहमस्मि इति पृष्टवान्, अस्माकं सम्बन्धः तत्र वर्तते। नाम तादृशः अस्माकं सम्प्रदायः, अस्माकं भारतीयसंस्कृतेः इदं मूलं लक्ष्यं भवति। अनन्तरं किम् आगतमिति वयं सर्वेपि जानीमः। बुद्धः अपि तस्य परिहाराय बहु कृतवान्। तदेव वयं पश्येम, गुरुशिष्यसम्बन्धः अत्यन्तं मधुरः भवेत् चेदेव सामाजिकसमरसता आयाति। ज्ञायते किल? अतः गुरुशिष्यसम्बन्धे अधुनातने काले गुरुशिष्यसम्बन्धः मैत्रीसम्बन्धः इव जातः, ततोपि अन्यादृशः जातः। तर्हि तेन किमपि न भवति। गुरुः नाम गुरुरेव भवति भो। नाम यद्यपि तदेव कथ्यते किल, पुष्कलेन धनेन वा गुरुशुश्रूषया विद्या। शुश्रूषा नाम सेवा न, श्रोतुमिच्छा। गुरुं शृणोति चेत्, अधुना शुश्रूषा नाम सेवां कारयित्वा किमपि न पाठयित्वा छात्रान् अन्यथा कुर्वन्ति इति भावना न भवेत्। पुष्कलेन धनेन वा अथवा विद्यया विद्या, नाम एतादृश ऋतुपर्णः नलः विद्यया विद्या तादृश भवति।
तत्र अस्मिन् सम्बन्धे मम सीमा कृता। सीमा कथं कृता इत्युक्ते सामाजिकसमरसता इत्यनेन सधर्मणां समरसता इत्युक्ते मधुरता सम्बन्धः केषु भवेत् इति चेत् गुरुशिष्ययोः भवेत्। नाम पश्यन्तु, रामायणे वयं पश्येम, अत्र नास्ति तत्र नास्ति कुत्रापि न भवति, एवं तदुच्यते औपचारिकशिक्षा न भवति, अनौपचारिकशिक्षा भवति। अयं विश्वामित्रः आगतवान्, आगत्य रामलक्ष्मणौ नीतवान् स्वाश्रमसंरक्षणाय। तर्हि स्वाश्रमसंरक्षणाय दायित्वान् यागः करणीयः, तस्य राक्षसाः यान्ति, तेभ्यः रक्षणम् अस्माभिः प्राप्तव्यम् इति नीतवान्। किन्तु स एव कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते इत्यारभ्य एकवारं रामायणं पश्यन्तु। रामायणे वाल्मीकेः हृदयं किं भवति इति। ऊनषोडशवर्षे मे रामो राजीवलोचनः इति कथयति। तस्मिन् समये गङ्गानदीतीरे स्वयमेव शाद्वलं कोमलघासादिकम् आस्तार्य रामं सम्यक्तया कथाभिः विनोद्य विनोदनं कृत्वा सन्तोष्य निद्रापितवान्। अनन्तरं स एव गुरुः कौसल्या सुप्रजा रामपूर्वा सन्ध्या उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकं। स एव पुनः इत्युक्ते गुरोः तादृशः सम्बन्धः भवेत्। शिष्यस्यापि तथैव भवति। नाम पश्यन्तु, यदि अयं कथयति चेत् तदेव कर्तव्यम्। नाम अत्र किं कर्तव्यं, तत्र किं कर्तव्यं, तत्र धर्मः कः, नीतिः का, वर्गः कः, देशः कः इति नास्ति। अनौपचारिकशिक्षया बला अतिबला इति विद्ये विश्वामित्रः दत्तवान् रामस्य कृते, लक्ष्मणस्य च कृते। जृम्भकास्त्राणि स्वयमेव प्राप्तानि। अस्तु, नाम अनन्तरं वयं पश्येम। तर्हि यदा तु अयमेव विश्वामित्रः यागसंरक्षणार्थं कृता मध्ये ताटका आगता। इयं ताटका का अस्ति? स्त्रीवधः न कर्तव्यः इति अयं जानाति। किन्तु विश्वामित्रस्य आदेशानुसारं सद्यः राक्षसी संहारः करणीयः, तस्य शापो भवति, तस्य शापनिवारणं कर्तव्यमिति सद्यः कृतवान्। पश्यन्तु कीदृशः मधुरः सम्बन्धः। नाम पश्यन्तु, वाल्मीकेः हृदयं वयं पश्येम समरसता विषये। एकः वर्गः रामपक्षः भवति भो, अपरः वर्गः कस्य पक्षः भवति? रावणवर्गः। तर्हि रामवर्गे एतेषु त्रिषु सम्बन्धेषु सम्यक्तया मैत्रीं मधुरतां साधितवान्। स्नेहं नाम पश्यन्तु, प्रजापालकसम्बन्धः, स्नेहं दयाञ्च सौख्यञ्च यदि वा जानकीमपि आराधनाय लोकस्य मुञ्चतो नास्ति मे व्यथा इति। नाम प्रजापालकसम्बन्धः ज्ञातुं शक्यते। कच्चित् सर्गः एकः वर्तते अरण्यकाण्डे। तस्मिन् सर्गे एकैकमपि जनं, नाम किं कथयति, रजकान् पृच्छति, पशुपालकान् पृच्छति, वणिजः पृच्छति वणिजां कथं स्थितिः इति। एवं रूपेण तद् ज्ञायते। तर्हि सर्वेषामपि तेषां तत्र विषयः तत्र संरक्षितो भवति। अयमेव प्रजापालकसम्बन्धः। मैत्रीसम्बन्धः कः भवति इत्युक्ते अयं सुग्रीवस्य एवमेव रामस्य मैत्रीसम्बन्धः तादृशः भवति। नाम एतावत्पर्यन्तमागतं। रावणपक्षे वयं गच्छेम। यद्यपि गुरवः तम् आदिशन्, किन्तु तथापि तेषाम् आदेशं न पालितवान्, सीता न दत्ता। तेनैव कारणेन तस्य विनाशो जातः।
यस्मिन् समाजे यस्य च नाम ये मधुरता सम्बन्धः गुरुशिष्ययोः न भवति चेत् स समाजः दूरं गच्छति। इदमेव वाल्मीकिः स्वकीये रामायणे सम्यक्तया प्रतिपादितवान्। एकत्र रावणपक्षे तद् प्रत्युदाहरणमिति कथ्यते। रामपक्षे उदाहरणं गुरुशिष्यसम्बन्धः अत्र समीचीनः अस्ति, तेन कारणेन रामस्य जयो जातः। रावणपक्षे तथा नास्ति, तेन कारणेन तदानीं तस्य अपजयो जातः, पराजयो जातः। अधुनापि रामादिवद् वर्तितव्यं न रावणादिवत् इति उभयत्रापि उपदेशः क्रियते। मैत्रीसम्बन्धे वयं पश्येम। तर्हि मैत्रीसम्बन्धः कथमासीत् इत्युक्ते मारीचेन सह मैत्री आसीत्। मारीचः तत्र स्वकीयं कथयति, एवं वञ्चनं न कर्तव्यं, त्वया इतः विरम्यताम्, अहं न करोमि इति यदा कथयति तदानीं भवान् न गच्छति चेत् अहमेव मारयामि इति कथयति। इयं मैत्री वा? एवं रूपेण समरसता नास्ति रावणपक्षे, किन्तु रामपक्षे अस्ति इति इयमेका समरसता। अनन्तरम् अयमेव वाल्मीकिः विशेषतया स्वयमेव प्रविश्य स्वस्य पात्रमपि कृत्वा उत्तरकाण्डे पुनः समरसतां दर्शयति। अयमेव वाल्मीकिः पश्यन्तु, तत्र कुत्र गुहस्य विषये नाम तीर्त्वा भूतेशमौलिस्रजमवरधुनीम् आत्मनासो तस्मै सौमित्रिमैत्रीम् अयमुपकृतवान् आतरन्नाविकाया। तदेव दर्शयति वाल्मीकिः रामायणे। नाम किं कथयति, इति गुहः अस्ति किल, सोऽपि निषादराजः, निषादोऽपि सन् एतेषां समरसता आसीत्, मधुरसम्बन्धः आसीत्। रामस्य पार्श्वे किमपि नास्ति, अरण्यं गच्छति, त्रयः एते भवन्ति, रामः लक्ष्मणः सीता च। एतेषां तत्र यानस्य कृते किमपि धनं देयं, तस्य पार्श्वे धनं नास्ति चेत् सौमित्रिमैत्रीं कृतवान्, इदमेव दापितवान्। अत्र समरसता अस्ति। अनन्तरञ्च वयं पश्येम, अरण्यकाण्डे गच्छेम। नमस्थालीपलाकन्यायेनैव अहं कथयामि। अरण्यकाण्डे गच्छेम। सधर्म इत्युक्ते अयमपि मानवः, वाल्मीकिरपि मानवः, रामोऽपि मानवः, राममाध्यमेन दर्शयति। किं दर्शयति? शबरी इति काचन आसीत्, सा च अत्यन्तं भक्ता, अपि च किराता वा कदाचित् शबरी जातिः एका वर्तते, शबरा सैन्या इति गच्छति किल, शबरा। इयञ्च तस्यामपि जातो नाम वर्गे जातापि रामस्य प्रतीक्षां करोति। कथं कीदृशी मधुरता, इयं माधुर्यं तत्र वर्तते। प्रतिदिनं गत्वा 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 मधुरफलानि आनीय रामः आगच्छति इति धिया रामं भक्षयति, नाम भोजयति। तर्हि इयं मधुरभावना वाल्मीकेः दृष्टिकोणे। अनन्तरं वयं पश्येम, एतावत्पर्यन्तं नास्ति। सुग्रीवः अपि सधर्मा न भवति इति वयं चिन्तयामः, किन्तु रामस्य सुग्रीवस्य च यत् कष्टमासीत्, यत् समानमासीत्, राज्य अपहरणं, राज्यत्यागः, दारापहरणम्, उभयत्रापि समानम्। उभयोः मैत्री आसीत्, तत्र समरसता अस्ति। इत्युक्ते कदा कदाचित् प्रजापालकसम्बन्धे वाल्मीकिरेव कथयति सीतामाध्यमेन, अरे अरण्ये त्वं गतवान्, तर्हि किमर्थम् एतान् राक्षसान् हन्ति इति चेत् एते सर्वेपि अस्माकम् अयोध्याराज्यस्य भूखण्डाः। अत्र यः कोऽपि क्लेशमनुभवति चेत् शासकस्य भवति। अधुना शासकः भरतः भवति,
भरतोऽपि न कृतवान्, पादुके पट्टाभिषेकं कृतवान्, सा अन्या कथा। अत एव एतेषां रक्षणं मया कार्यमिति कथयति। प्रजापालकसम्बन्धः, गुरुशिष्यसम्बन्धः, मैत्रीसम्बन्धः, मैत्रीसम्बन्धेपि मया कथितं। तर्हि एतावत्पर्यन्तमागतम्। अनन्तरम् अयमेव वाल्मीकिः एकमेव रामं बहुधा दर्शयति भो। इत्युक्ते सामाजिकदृष्टिकोणेषु रामं दर्शयति। एकः बिन्दुः रामः इत्युक्ते वाल्मीकिः। वाल्मीकिरेव नायकः भवति, सर्वत्रापि नायकः कविरेव भवति, सर्वाणि पात्राणि कविरेव भवति, किन्तु विशेषतया नायके यत्र च एतादृशा विलक्षणताः दर्शनीयाः तत्र भवन्ति। तदानीं किं भवति, विभीषणस्य पार्श्वे विभीषणस्य शरणागतिः भवति किल, तत्र सम्बन्धः समीचीनः नासीत्, तत एव अत्र आगतवान्। तर्हि शत्रुरपि भवतु, विधर्मापि भवतु, राक्षसोऽपि भवतु, अपकारी वा भवतु, सकृदेव प्रपन्नाय तवास्मि इति च याचते अभयं सर्वभूतेभ्यः ददाम्येतद्व्रतं मम। एकवारं शरणमागतः चेत् शरणागतत्राणं परमो धर्मः भो। शरणमागतम् आगतं वा कदाचिदपि नैव त्यजेम, अयं नियमः। अत एव तव अस्मि इति याचते अभयं सर्वभूतेभ्यो ददाम्येतद्व्रतं मम। एवं रूपेण वाल्मीकिः स्वकीयदृष्टिकोणं सामाजिकसमरसताविषये दर्शितवान्। यद्यपि वाल्मीकिरपि स्वयं च अरण्ये वसन्नपि राज्ञां विषये, एवमेव ऋषीणां विषये, मुनीनां विषये, अन्यत्र विषये सर्वत्रापि एतादृशा तत्र समरसता भावः तत्र दर्शितो भवति। अत एव रामचरितमानस एक सामाजिक दृष्टिकोण, माने उनके समन्वयवादः, ऐसा भी है ना समन्वयवादः। नाम कैसे समन्वयवादः इत्युक्ते सर्वेषां समाजसमन्वयवादः रामचरितमानस में यत्र कुत्रापि गच्छतु वा इदमेव रामायणम्, अयमेव रामः, वाल्मीकिरेव तत्रापि प्रतिस्फुरति। तादृश वाल्मीकि योगवासिष्ठमपि रचितवान् इति अहं कथितवान्। योगवासिष्ठेपि अनेकाः कथाः सन्ति, यत्र च समाजविषये तस्य दृष्टिकोणः अत्यन्तं रमणीयः, नाम पारदर्शिनी भवति। अयमेकः विषयः। चूडाला इति काचन आसीत्, नाम तत्र किं जातं, सा च अत्यन्तं विदुषीमणिः, स्वयं ब्रह्मज्ञात्री भवति, ब्रह्मज्ञानं प्राप्नोति। तस्य भर्तुः उपदेशं कृतवती, यावत्पर्यन्तम् अहङ्कारत्यागो न भवति तावत्पर्यन्तं कस्यापि समाजस्य, नाम कस्यापि ब्रह्मणः ज्ञानं न भवति, समाजे विकासः न भवति। सेल्फ सरेंडरिंग, आत्मसमर्पणबुद्धिः यत्र भवति तत्रैव मोक्षः भवति इत्यपि तेन। ईदृशाः कथाः अनेके सन्ति। योगवासिष्ठे इदमपि अस्ति। अधुना करोना विषये कीकटी इति काचन भवति इति, एतादृशाः कथापि वाल्मीकिः रचितवान्। अस्मिन् सन्दर्भे कदाचित् वक्तव्यम् इति धिया मया योगवासिष्ठमपि परामृष्टम्। अधुना तु मम कथनस्य सारः भवद्भिः गृहीतः इति मन्ये। यत्र च मधुरतासम्बन्धः भवति तत्रैव समाजस्य समरसता आयाति। मधुरतासम्बन्धः कुत्र भवेत् समाजे इत्युक्ते प्रजापालकसम्बन्धे, एवमेव मैत्रीसम्बन्धे, गुरुशिष्यसम्बन्धे। अधुना तु गुरुशिष्यसम्बन्धे समरसता भवतु इति, अपि च प्रजापालनसम्बन्धः अपि समरसता भवेत्। अनन्तरं च मैत्रीसम्बन्धे तु भवत्येव इति एतावत्पर्यन्तं किञ्चिदिव यथा समयं, यथा सम्भवं, यथामति
यथा उच्यते प्रेक्षकं मया प्रतिपादितम् ईदृशाः अवकाशाः भवन्ति चेत् अहमपि सूचनीयः कदाचित् भवद्भिः सह अहमपि सहभागं स्वीकरोमि संस्कृतभारत्यै नमो नमः जयतु संस्कृतं जयतु भारतं भवतु धन्यवादाः You have to download it. వాడిని ఒకసారి అయింటే మరి ఇక్కడ వీళ్ళు ఏం చెప్పట్లేదు నేను నాకు ఇచ్చిన టైం అయింది నేను చెప్పడానికి వీటిది ఏది మనం తీసుకోవాలి నేను పక్కన పెట్టినా లేకపోతే నేను బయలుదేరితే నువ్వు మూసేస్తావా వాళ్ళే అందులో సమీర్ ఇవ్వండి ఎక్కడ ఇదే ఇదే వచ్చేసి సరే అదే కానీ ఇప్పుడు ఏమైంది